నా పేరు హాస్యప్రియ. మా నాన్న పేరు కళ్యాణ్ రామ్. మా అమ్మ పేరు కృష్ణవల్లి. నేను థర్డ్ క్లాస్ చదువుతున్నాను. నేను సిక్స్త్ చాప్టర్ చెప్పబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అది షష్టోధ్యాయः. ఆత్మసంయమయోగः. శ్రీభగవానువాచ అనాశ్రితः కర్మఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగి చ న నిరగ్నిర్న చాక్రియః యం సన్యాసమితి ప్రాహుః యోగం తం విద్ధి పాండవ న హ్యసన్యస్త సంకల్పః योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्ततस्यैव शमः क्षमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु मत्कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उत्थरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तदा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनः सुहृन्मित्रार्युदासीना मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पाकेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनेचं शैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यात्सने युञ्ज्यात् योगमात्मविशुद्धये समं कार्यशिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं त्वं दिशश्चानवलोकयन् प्रशान्तमनसं ह्येनं योगिनं మళ్ళీ దిశశ్చానవలోకయన్ ప్రశాంతాత్మా प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्तासीत मत्परः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः మళ్ళీ చెప్పినాను యుక్త ఆసీత మత్పరః युक्तासीत मत्परः युञ्जन्नेवं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः కాదు యోగి योगी नियतमानसः शान्तिं निर्वाण परमां मत्संस्थामति गच्छति नात्यश्न्यतस्तु योगोऽस्ति न चैकान्तमनश्न्यतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तथा यदा दीपो निवातस्तः नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्र परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितः चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः
यस्मिन् स्थितो न दुःखेन गुरुणापि विचार्यते तं विद्या दुःखसंयोग नियोगं योगसंज्ञितं स्वैश्चयेन योक्तव्यः योगो निर्विण्णचेतसा सङ्कल्पः प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनस्सैवे मनस्सैवेन्द्रियज्ञानं विनियम्य समं ततः शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थितं ततस्ततं नियम्यैतत् आत्मन्येवावशन्नयेत् प्रश युञ्जन्नेवं प्रशान्तमनसं प्रशान्त प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्पशं युञ्जन्नेवं तदात्मानं योगी नियत योगी नियतमानसः शान्तिं యోగి निर्वाण మళ్ళీ తప్పు योगी చెప్పావు మళ్ళీ विगत చెప్పు. योगी विगत ఉమ్, योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येतत्त्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमादिफलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं ఉమ్. श्रीभगवानुवाच पार्थ नैवेह नामुत्र అసంశయం श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गुह्यते असंयतात्मना योगः दुष्पापैति मे मतिः वस्त्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयतिष्ठद्धयोपेतः योगाचलितमानसः योगाचलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रविमनश्यति अप्रतिष्ठो महाबाहो अप्रतिष्ठो महाबाहो अप्रतिष्ठो महाबाहो విమూఢో अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपति ఉమ్. एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यसंशयस्यास्य चेता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीवताङ्गेः योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमता एतद्धि दुर्लभतरं लोके जन्म यतीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वतेहिकं यत् ते च ततो भूयः संसिद्धौ कुरु नन्दन
तन्नर पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दद्ब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको हम्म तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगी मामपि सर्वेषां मद्गतेनान्तरात्मनां श्रद्धावान् लभते यो मां समे युक्ततमो मतः మళ్ళీ చెప్పు నాన్న శ్రద్ధావాన్ భజతే श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः నా శ్లోకాలు ఇంకొక 3 టైమ్స్ 4 టైమ్స్ ప్రాక్టీస్ చేయనన్నా మర్చిపోతున్నావు కదా. అలాగే కొన్ని చోట్ల నన్న వర్డ్స్ మారుస్తున్నావు నాన్న. ఇక్కడ ఎక్కడో చెప్తాను చూడు. ఒకసారి యతో యతో నిష్ఠరతి చెప్పు నాన్న. 26 यतो శ్లోక. यतो यतो निश्चरति मनश्चञ्चलमस्थितं ततस्ततो మస్థిరం नियम्येतत् నాన్న అక్కడ. నాన్న మస్థిరం. मस्थिरं చెప్పు కంటిన్యూ చేయి. తతస్తతో ततस्ततो नियम्येतत् आत्मन्येव वशं नयेत् ఇందాక ఆత్మన్యేవా అని చెప్పు, అక్కడ దీర్ఘం లేదు. ఇప్పుడు బాగానే చెప్పు. ఆత్మన్యేవ వశం నయేత్. ఒక్కసారి ఉండు ఇక్కడ. ఇది ప్రశాంతాత్మ విగత భీహి. ఇవి కొంచెం యుంజన్నేమో సదాత్మను. అవి 28 ఒకటి 15 ఒకటి జాగ్రత్తగా చూడాలి. ఓకేనా. ఇంకా ఓకే మ్యామ్ ఆ, 18 శ్లోకం ఒకసారి చెప్పు. యదా వినియతం చిత్తం. यदा विनियतं चित्तम् आत्मन्येव ఉమ్, వతిష్ఠతే. आत्मन्येवागतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तथा ఆ ఇందాక తథాకి మహాప్రాణం చెప్పు. అక్కడ లేదు మహాప్రాణం, తదా అంతే. ఓకేనా. ఓకే ఇదొక్కసారి మ్యామ్ చెప్పినాను. సంకల్ప ప్రభావాన్ని ఒకసారి చెప్పినానా. 24 శ్లోక. सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनः सैवेन्द्रियज्ञानं विनियम्य జ్ఞానం समन्तत् కారణం అక్కడ మన శైవేంద్రియ గ్రామం. मनः ఓకేనా. सैवेन्द्रियग्रामं వినియమ్య विनियम्य సమం తథా समन्ततः చేయకూడదత్తనేనా. మర్చిపోకుండా जयगुरुदत्त ఇంకొక 4 టైమ్స్ ప్రాక్టీస్ అయ్యి. ओके मैम ఓకేనా.